नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रीगुरुभ्यो नमः। तत्र आनन्दमयपर्याये इदानीं वयं स्मः। आनन्दमयः कुतः न आत्मा इति सिद्धान्तिभिः उच्यमानमासीत्। तथा च आनन्दमयः आत्मा इति ये वृत्तिकाराणां मतं तस्य मतस्य निराकरणाय अर्थात् तन्मते ये विरोधाः भवन्ति तेषां प्रदर्शनाय च आरम्भः कृतः। तर्हि कथं तत्र विरोधः प्रदर्शितः, कुतः आनन्दमयः न आत्मा भवितुमर्हति इत्यत्र नैकानि प्रमाणानि अथवा नैके विरोधाः प्रदर्शिताः। आनन्दमयः इत्युक्ते कार्यात्मा एव सः। कार्यात्मा नाम सोपाधिकः एव आत्मा, न तु शुद्धः इति आरब्धम्। अनन्तरम् अन्नमयादि यथा तत्र अन्नादि कोशेषु अन्नमयादिकोशेषु यथा भौतिकत्वं वर्तते तद्वदत्रापि आनन्दमयकोशेऽपि भौतिकत्वं वर्तते। तथा च अयमानन्दमयकोशः भौतिक एव इत्युक्तम्। कुतः इति चेत् तदधिकारात् मयट् प्रत्ययाच्च इति तत्र हेतुद्वयम् उपन्यस्तम्। अधिकारः अत्र अनात्मनः एव वर्तते, अर्थात् अन्नमयादि कोशेन कोशदर्शनद्वारा शुद्धस्य आत्मनः तदाधारभूतस्य पुच्छशब्दनिर्दिष्टस्य ब्रह्मणः दर्शनार्थमेव पञ्चकोशानाम् अत्र उपन्यासः क्रियमाणो वर्तते। तत्प्रवाहपतितत्वात् नाम तदधिकारपतितत्वात् अन्तिमपर्याये श्रूयमाणस्य आनन्दमयस्यापि यथा अन्नमयादीनां तत्र भौतिकत्वं तद्वदेव आनन्दमयस्यापि इति वक्तव्यम्। भौतिकत्वं नाम अत्र अनित्यत्वम् इत्यादि दोषविशिष्टम् इत्यर्थः, नाम कार्यात्मत्वम् इत्यर्थः। कार्यात्मत्वं नाम ह्यः तत्र तद्विषयेपि उक्तम्। वस्तुतः अविद्यारूपत्वादेव नाम अविद्याविकारत्वादेव अस्य कोशस्य सादित्वं न भवति, अपि तु अनादित्वम्। अत एव कार्यात्मत्वं कथम् इति चेत् तथा न जन्यत्वम् इति नार्थः अत्र, अपि तु बाध्यमानत्वम् इत्यर्थः। तथा च अबाधितस्वरूपत्वं शुद्धस्य आत्मनः, अस्य तु बाधितत्वं वर्तते, बाध्यमानत्वं वर्तते इत्यतः कार्यत्वम् इत्यभिहितम्। द्वितीयं तावत् मयट् प्रत्ययः श्रूयते। पञ्चस्त्वपि पर्यायेषु श्रूयमाणस्य मयट् प्रत्ययस्य नाम चतुर्षु पर्यायेषु श्रूयमाणस्य मयट् प्रत्ययस्य विकारार्थकत्वं स्वीकृत्य अत्र प्रमाणेन विना मयट् प्रत्ययस्य केवलं प्राचुर्यार्थः यदि स्वीक्रियते स च अन्याय्यः इति भाष्यकारैः निरूपितम्। तदुपरि न केवलं मयट् प्रत्ययस्य नाम प्राचुर्यार्थकत्वस्वीकारे अन्याय्यत्वम्, अपि तु आनन्दमयः इत्यस्य तत्र आनन्दप्राचुर्यम् इति यदि स्वीक्रियते तदानीं प्रतियोगिनः अल्पत्वम् इत्यर्थः आयाति। यदि आनन्दमयः आत्मा स्यात् तदानीम् आनन्दमयः इत्युक्ते आनन्दप्रचुरः,
तथा च दुःखस्य अल्पत्वं तस्मिन् वर्तते, अर्थात् दुःखसम्बन्धः दुःखस्य वर्तमानत्वम् अस्ति इति सिद्ध्यति। अतः दुःखम् अल्पमस्ति चेदपि विवेकिनां कृते तत् त्याज्यं भवति। आत्मस्वरूपं तु मुमुक्षुभिः तत्तु उपादेयं वर्तते, अत एव तत्र मुमुक्षुत्वं च जायते। किन्तु ईषदपि दुःखसम्बन्धः यस्य वर्तते तस्य कृत्स्नतया हानमेव शास्त्रैः प्रतिपाद्यते इत्यतः सर्वं दुःखं विवेकिनाम् इत्यादि योगसूत्रदृष्ट्यापि वस्तुतः इदं हेयमेव भवति। यथा एकेन बिन्दुना विषेण सम्पृक्तम् अन्नं कृत्स्नतया परित्यज्यते, तद्वत् ईषद्दुःखसम्पृक्तमपि सम्पृक्तोऽपि आनन्दः कृत्स्नतया परित्यक्तव्यो भवति। अतः आनन्दमयः इत्यत्र मयट् प्रत्ययस्य प्राचुर्यार्थत्वं यदि स्वीक्रियते तदानीं दुःखस्य अल्पत्वम् अर्थात् अल्पदुःखस्य वर्तमानत्वं जायते इत्यतः तदपि त्याज्यमेव स्यात्। तदानीं ब्रह्मणः उपादेयत्वं कथं सिद्ध्यति इति तत्र बाधकत्वमपि तस्य प्रदर्शितम्, अर्थात् बाधकप्रमाणमपि प्रदर्शितम्। ततः परम् अन्नमयस्य कुतः आनन्दमयस्य कुतः आत्मत्वं नास्ति इत्यत्र उपसङ्क्रमणश्रुतिरपि प्रदर्शिता। उपसङ्क्रमणं नाम प्राप्तिरित्यर्थः इदानीं स्वीक्रियते। तथा च प्राप्तिरिति यदि स्वीक्रियते तदानीं सर्वेषु पर्यायेषु उपसङ्क्रमणं श्रूयते। तद्वदत्रापि आनन्दमयस्य तत्र उपसङ्क्रमणं नाम विज्ञानमयात् आनन्दमयस्य उपसङ्क्रमणं श्रूयते। तदानीं तत्र आत्मनि कर्तृकर्मभावः विरुध्यते इति एकः अर्थः उक्तः। द्वितीयश्च तावत् अत्र गौणी भवतु सा प्राप्तिः इति या शङ्का कृता तस्याः एवं समाधानं वक्तुं शक्यते यत् वस्तुतः वाच्यार्थस्य तत्र बाधे सत्येव गौणार्थः स्वीक्रियते। अतः अत्र तु बाधकं किमपि नास्ति, बाधकं प्रमाणम् अत्र नोपलभ्यते इत्यतः उपसङ्क्रमणविधिः यथा अन्यत्र नाम अन्येषु कोशेषु उपसङ्क्रमणं श्रूयते अन्येन अन्यप्राप्तिरिति तद्वदत्रापि स्वीकर्तुं शक्यम् इत्यतः अत्र तथा अस्वीकारे किमपि प्रमाणं नोपलभ्यते इत्यतः बाधकं प्रमाणं नोपलभ्यते इत्यतः आनन्दमय इत्यत्रापि उपसङ्क्रमणं श्रूयते। तत्तु मुख्यार्थ एव न तु गौणार्थः इति उक्तम् इति नैकानि प्रमाणानि प्रदर्शितानि। ततः परं यथा अन्नमयमात्मान उपसङ्क्रामति इति अर्थात् अन्नमयादिकोशेषु उपसङ्क्रमणं यथा श्रूयते तत्र मुख्यमेव उपसङ्क्रमणं तद्वदत्रापि मुख्यमेव उपसङ्क्रमणं भवतु, न च आत्मनः एव उपसङ्क्रमणम्। यदि आनन्दमयः तत्र आत्मा किञ्च तत्र उपसङ्क्रमणं च मुख्यं तदानीम् आत्मानं प्राप्नोति इत्यर्थः आयाति। तदानीम् अधिकारविरोधात् असम्भवाच्च। अतः इदं न सम्भवत्यपि। कुतः इति चेत् स्वात्मा स्वात्मानं प्राप्नोति इति न सिद्ध्यति मुख्यार्थे स्वीक्रियमाणे। न हि आत्मना एव आत्मनः उपसङ्क्रमणं सम्भवति स्वात्मनि भेदाभावात्। आत्मभूतं च ब्रह्म संक्रमितुः। यः संक्रमिता अत्र श्रूयते सः आत्मभूत एव वर्तते, तथा च आत्मभूतः एव आत्मानं प्राप्नोति इत्यर्थः आयाति। तर्हि भवतां मतेऽपि सिद्धान्ते वा कथम् इति चेत् तद्वयम् अग्रे प्रदर्शयिष्यामः। उपसङ्क्रमणश्रुतिः यत्र श्रूयते तत्रैव वयं वस्तुतः उपसङ्क्रमणं नाम किं रूपम् इत्यादि वयं सिद्धान्तदृष्ट्या तु अग्रे तत् चर्चयिष्यामः। इदानीं तु आनन्दमयः इत्यस्य वस्तुतः शुद्ध आनन्दरूपत्वं नाम आत्मरूपत्वं न सम्भवति इत्यत्रैव अस्माभिः प्रमाणं प्रदर्श्यते। किञ्च इतोपि तत्र आनन्दमयस्य आत्मत्वे शुद्धात्मत्वे बाधकं किञ्चित् प्रदर्श्यते। शिर आदिकल्पना अनुपपत्तेश्च इति। तथा च अनुपपत्तेः इदानीं प्रदर्श्यमाणाः वर्तन्ते। अन्या काचित् अनुपपत्तिरस्ति अस्मिन् मते शिर आदिकल्पना अनुपपत्तेश्च। यदि आनन्दमयः शुद्धः आत्मा ज्ञेयः आत्मा यश्च आत्मा तत्र उपक्रमे श्रुतः स एव आत्मा अत्रापि इति यदि स्वीक्रियते तदानीं शिर आदिकल्पना अवयवकल्पना नैव उपपद्यते इति अन्या काचित् अनुपपत्तिः। शिर आदिकल्पना अनुपपत्तेश्च इत्यतः इदानीम् आरम्भः कर्तव्यो वर्तते। अत्र शिर आदिकल्पना श्रुता अस्ति, तत् अत्र न सम्भवति इत्यर्थः। यतः अवयवी अत्र खलु भवद्भिः विवक्षितः। कः अवयवी अस्ति इति चेत् ब्रह्म। तस्य ब्रह्मणः अवयविनः अवयवकल्पना कथम्? अतः
तत्र शिर आदि अवयवकल्पना नोपपद्यते। न हि यथोक्तलक्षणे आकाशादिकारणे अकार्यपतिते शिर आदि अवयवरूपकल्पना उपपद्यते। तादृश अनुपपत्तेः विवरणं कुर्वन्ति। न हि यथोक्तलक्षणे इत्यनेन सत्यं ज्ञानमनन्तं ब्रह्म इत्यनेन यत् स्वरूपलक्षणमुक्तं तादृशं ब्रह्म अत्र संगृह्यते। तथा च यथोक्तलक्षणे नाम स्वरूपलक्षणं यद्वर्तते सत्यं ज्ञानम् अनन्तं ब्रह्म इति तादृश स्वरूपे ब्रह्मणि इत्यर्थः अथवा ब्रह्मणः इत्यर्थः। आकाशादिकारणे प्रथमेन यथोक्तलक्षणे इत्युक्ते सत्यज्ञानानन्त स्वरूपे, आकाशादिकारणे इत्यनेन तटस्थलक्षणं यदुक्तं तस्माद्वा एतस्माद् आत्मना आकाशः सम्भूतः इत्यनेन तटस्थलक्षणं ब्रह्मणः उक्तं। किं नाम तटस्थलक्षणम् इति चेत् यावल्लक्ष्यकालमनवस्थितत्वे सति यद्व्यावर्तकं तत् तटस्थलक्षणस्य लक्षणं। यावल्लक्ष्यकालं न तिष्ठति तत्, यथा गन्धवती पृथिवी इत्यर्थः। गन्धवती पृथिवी इत्युक्ते गन्धवत्वं पृथिव्याः लक्षणम्। इदं कीदृशलक्षणमिति चेत् तत् तटस्थलक्षणं। यतः यावल्लक्ष्यकालं पृथिवी यावत्कालं तिष्ठति तावत्कालं गन्धवत्वं न तिष्ठति। यतः गन्धः गुणश्च द्रव्ये समवायसम्बन्धेन भवति। तत्र उत्पत्तिकाले तस्य एकस्मिन् क्षणे अभावः नैयायिकैः प्रतिपाद्यते। इत्थम् अत्र यथा तत्र यावल्लक्ष्यकालं न तिष्ठति चेदपि लक्ष्यस्य लक्ष्येतरेभ्यः व्यावर्तनं करोति, तादृशम् इदं लक्षणम्। तथा च जगद्द्वारा ब्रह्म लक्ष्यते। जगतः कर्तृत्वं, जगतः सृष्टिकर्तृत्वं, स्थितिकर्तृत्वं, लयकर्तृत्वं च यस्मिन् वर्तते तद् ब्रह्म इति ब्रह्मणः ईश्वरस्य तटस्थलक्षणमत्र प्रतिपादितमस्ति। ईदृशतटस्थलक्षणलक्षितस्यापि ब्रह्मणः इत्यर्थः। तथा च सत्यज्ञानानन्तस्वरूपस्य जगतः सृष्टिस्थितिलयकारणीभूत ब्रह्मणः अथवा ब्रह्मणि आकाशादिकारणे अकार्यपतिते नाम कार्यकोटिप्रविष्ट एव अन्नमयादौ शिर आदिकल्पना दर्शनात्। अर्थात् पूर्वतनकोशेषु चतुर्ष्वपि पर्यायेषु कार्यकोटिपतितानाम् एव अन्नमयादीनां शिर आदि अवयवकल्पना कृता वर्तते। अत्रापि तथैव स्वीकर्तव्यं। नो चेत् अत्र अन्तिमपर्याये श्रूयमाणः यः आनन्दमयः सः कोशः एव ब्रह्मरूपः इति स्वीक्रियते। तदानीं तस्य ब्रह्मणः कार्यत्वं नास्ति। कार्यत्वं नास्ति इत्यत एव नाम शुद्ध ब्रह्म इति स्वीक्रियते। तदानीं शुद्धस्य ब्रह्मणः कार्यत्वं नास्ति, अविकार्योऽयमुच्यते इत्यादिना कार्यत्वनिषेधः कृतः श्रुत्या। तादृशे ब्रह्मणि अकार्यपतिते शिर आदि अवयवरूपकल्पना नोपपद्यते। न उपपद्यते, न इति पूर्वमेव अस्ति, न उपपद्यते इति योजनीयम्। शिर आदि अवयवरूपकल्पना अर्थात् एतादृश अवयवकल्पना न उपपद्यते इत्यर्थः। कुतः? सत्यज्ञानानन्तादिस्वरूपस्य ब्रह्मणः अवयवकल्पना न सम्भवति। यतः निरवयवत्वादेव निष्कलो निरञ्जनः इत्यादि श्रुत्या शुद्धस्य ब्रह्मणः निरवयवत्वं श्रूयते। किन्तु अत्र आनन्दमयपर्यायेऽपि यथा शिरा इत्यादीनाम् अवयवानां कल्पना कृता इत्यनेनैव ज्ञायते अस्य आनन्दमयस्य कार्यत्वमिति। तथा च कार्यत्वभिन्ने आत्मनि शुद्धे आत्मनि अवयवकल्पना न सम्भवति। यदि अवयवकल्पना कर्तव्या तदानीं शुद्धात् आत्मनः अस्य आनन्दमयकोशस्य भेदः स्वीकर्तव्यः। तथा च किं जातम्? इदम् अयं च आनन्दमयकोशः न शुद्धं ब्रह्म इति जातम्। तत्र प्रमाणमपि प्रदर्श्यते। अदृश्ये अनात्म्ये अनिरुक्ते अनिलयने अस्थूलमननु नेति नेत्यात्मा इत्यादि विशेष अपोह श्रुतिभ्यश्च। अर्थात् अवयवकल्पना कुत्र सम्भवति इति चेत् सावयवे वस्तुनि। तथा च कश्चन विशेषः तत्र स्यात्। इदानीम् इदं यद् शुद्धं ब्रह्म इदं तु निर्विशेषं ब्रह्म। कथं निर्विशेषम् इति चेत् सर्वेपि विशेषाः प्रत्यस्तमिताः श्रूयन्ते श्रुतौ। तर्हि तादृश ब्रह्मणः विशेष निषेधक श्रुतयः काः इति चेत् उच्यते अदृश्ये। अदृश्ये इत्यनेन दृश्यत्वरूपविशेषः निषिध्यते। यथा जगति दृश्यत्वं वर्तते, वृत्तिव्याप्यत्वम् अथवा फलव्याप्यत्वं वर्तते, न तथा अस्मिन् वर्तते। अतः अदृश्ये इत्युक्तम्।
अथवा इन्द्रियादि विषयत्वं न सम्भवति ब्रह्मणि अनात्म्ये अनिरुक्ते अनिलयने इत्यादि अनन्तरम् अस्थूलम् अनणु अनया श्रुत्या सर्वविध विशेषाः निषिद्धाः भवन्ति अनन्तरम् अनणु नेति नेति इत्यादि विशेष अपोह श्रुतिभ्यः एतादृश निर्विशेष ब्रह्मणः स्वरूप प्रतिपादक नैकाः श्रुतयः वर्तन्ते यथा अनिरुक्ते अनिलयने एवमेव निष्कलं निरञ्जनम् इत्यादि नैकाः श्रुतयः अत्र योजयितुं शक्याः याभिः श्रुतिभिः परमात्मनः परिमाणं अथवा तस्य जनिमत्वं षड्विधभावविकारत्वं अथवा शरीरराहित्यम् एते सर्वेपि अत्र उक्ताः भवन्ति तादृशे आत्मनि एतादृश अवयवकल्पना वक्तुं नैव शक्या इत्यर्थः अनन्तरं तथा च अत्र मन्त्रोदाहरणं प्रदर्शितम् इदानीं तदेव उच्यते मंत्रोदाहरण अनुपपत्तेश्च मंत्र उदाहरण अनुपपत्तिर्नाम पूर्वं ब्रह्मविदाप्नोति परम् इत्यनेन सत्यं ज्ञानमनन्तं ब्रह्म तत्र ब्राह्मणवाक्यमस्ति ब्रह्मविदाप्नोति परम् इति अनन्तरं मन्त्रः सत्यं ज्ञानमनन्तं ब्रह्म यतो वा इमानि भूतानि जायन्ते अथवा तस्माद्वा एतस्माद् आत्मना आकाशः सम्भूतः इत्यादि वाक्यैः यादृशस्वरूपं ब्रह्मणः प्रतिपादितं तत्स्वरूपत्वम् अस्य आनन्दमयस्य न सम्भवति अतः मन्त्र उदाहरण अनुपपत्तेश्च तन्न सम्भवति इत्यर्थः अनन्तरं न हि ब्रह्म इत्याशङ्काभावात् असन्नेव स भवति असद्ब्रह्मेति वेद चेत् इति मन्त्रोदाहरणम् उपपद्यते न हि प्रियशिर आदि अवयव विशिष्टे इदानीं प्रियशिरादि अवयव विशिष्ट इदानीं तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा इति शिरादिकल्पना कृता एतादृश प्रियशिर आदि अवयव विशिष्टे प्रत्यक्षतो अनुभूयमाने आनन्दमये तथा च प्रत्यक्षतः अनुभूयमाने नाम तादृश प्रियादयः सुखादीनां तत्र अज्ञातसत्ताकत्वं नास्ति इत्युच्यते अत्र तु सुखस्यैव नानाविधभेदाः प्रदर्श्यन्ते शिर आदि कल्पनया तथा च प्रियं मोदः प्रमोदः आनन्दः एते सर्वेपि आनन्दस्यैव नाम भिन्नाः प्रकाराः एते सर्वेपि सुखरूपत्वादेव तेषाम् अज्ञातसत्ताकत्वं नास्ति अत एव प्रत्यक्षतः अनुभूयमाने इत्युक्तम् न हि प्रियशिर आदि अवयवविशिष्टे प्रत्यक्षतः अनुभूयमाने आनन्दमये आत्मनि ब्रह्मणि नास्ति ब्रह्म इत्याशङ्काभावात् यदि अयमेव आनन्दमयः आत्मा शुद्ध आत्मा अथवा ब्रह्म इति यदि स्वीक्रियेत तदानीम् अग्रे अस्यामेव उपनिषदि असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनं ततो विदुरिति इति तत्र एकः पक्षः प्रदर्शितः तत्र किमुच्यते यः ब्रह्म नास्तीति वदति सः स्वयमेव नश्यति अथवा असद्भवति यस्तु ब्रह्म अस्तीति चिन्तयति सः सन् भवति इति तत्र प्रतिपादितमस्ति विवरणं तु अनन्तरं पश्यामः किन्तु अत्र किं प्रदर्शितमिति चेत् ब्रह्मणः अभावबुद्धिः यस्य भवति ब्रह्मणः असत्त्वबुद्धिर् ब्रह्मविषयक असत्त्वबुद्धिर्यस्य भवति तस्य ईदृशं फलम् इति अग्रे प्रदर्शितम् अयं विकल्पः कथमुत्पन्नः यदि आनन्दमयः एव ब्रह्मस्य आनन्दमयस्य सुखरूपत्वादेव तस्य अज्ञातसत्ताकत्वं नास्ति इत्यतः प्रत्यक्षेण अनुभूयते प्रत्यक्षेण नाम अपरोक्षतया अनुभूयते ईदृशस्य अपरोक्षतया अनुभूयमानस्य ब्रह्मत्वं यदि स्वीक्रियते तर्हि तस्य अज्ञातसत्ताकत्वं नास्ति इत्यतः तस्य अभावशङ्का तद्विषयक अभावशङ्का वा कथम् उदेतुं शक्या इति आशयः तदेव उच्यते न हि प्रियशिर आदि अवयवविशिष्टे प्रत्यक्षतः अनुभूयमाने आनन्दमये आत्मनि ब्रह्मणि नास्ति ब्रह्म इति आशङ्काभावात् आशङ्का एव नोत्पद्यते यतः उक्तप्रकारेण प्रत्यक्षतः अनुभूयमानः अयं तर्हि अस्य ब्रह्मत्वं स्वीकृत्य पुनः तस्य सत्त्वशङ्का नाम सत्त्वशङ्का नाम सत्त्वं ब्रह्म वर्तते न वा इति शङ्का यदि उच्येत तर्हि तद्विरुद्धं स्यात् नास्ति ब्रह्म इति आशङ्कायाः अभावात् असन्नेव स भवति असद्ब्रह्मेति वेद चेत् यदि ब्रह्म असदिति वेद असन्नेव सः भवति इति तस्य
फलमपि प्रदर्शितं श्रुत्या इति मन्त्रोदाहरणं नोपपद्यते। अत्रापि मन्त्र उदाहरणम् इति इदमपि उच्यते। पूर्वोक्तमपि एतदपि तथा च असन्नेव स भवति असद्ब्रह्मेति वेद चेदिति यद् मन्त्रोदाहरणं तदपि नोपपद्यते इति बह्व्यः अनुपपत्तयः अस्मिन् पक्षे वर्तन्ते। तथा च आनन्दमयस्य यदि ब्रह्मत्वं स्वीक्रियते तदानीं ब्रह्मणः अवयवित्वेन गृहीतत्वात् तस्य अग्रे प्रतिपाद्यते तत् पुनः अन्या काचित् अनुपपत्तिः प्रतिपाद्यते। का अनुपपत्तिर्नाम वाक्यमस्ति ब्रह्मपुच्छं प्रतिष्ठा इत्यपि च अनुपपन्नं पृथक् ब्रह्मण। अन्या काचित् तत्र अनुपपत्तिरस्ति। का अनुपपत्तिः? पश्यन्तु, इदानीम् एतावत् पर्यन्तं बह्व्यः अनुपपत्तयः उक्ताः, प्रमाणविरोधश्च उक्तः। तत्र अद्य शिर आदिकल्पना नोपपद्यते इति सा अनुपपत्तिर्दृष्टा। एवमेव तत्र अकार्यपतितत्वं ब्रह्मणः, अतः तस्य कार्यपतितानां प्रियशिर आदिकल्पना श्रूयते। तद्वदत्रापि कार्यत्वमस्ति चेदेव अवयवकल्पना कर्तुं शक्या इत्युक्तं। कार्यत्वं तु नास्ति शुद्धस्य ब्रह्मणः, अतः आनन्दमयस्य ब्रह्मत्वं न सम्भवति। अनन्तरम् अदृश्ये अनात्मे निरुक्ते अनिलयने इत्यादिना श्रुतिविरोधः, नाम श्रुत्या तादृशनिर्विशेषपरब्रह्मणः स्वरूपमुच्यते इति कृत्वा कश्चन विशेषः अत्र स्वीकर्तुं न शक्यः। सर्वेषां विशेषाणां निषेधः श्रुत्या एव कृतः इति कृत्वा सावयवत्वरूपविशेषोऽपि अत्र स्वीकर्तुं न शक्यः इति विरोधः प्रदर्शितः। ततः परम् असन्नेव स भवति असद्ब्रह्मेति वेद चेदिति यन्मन्त्रोदाहरणं तन्नोपपद्यते यदि आनन्दमयस्य ब्रह्मत्वं स्वीक्रियते चेत् इत्यपि उक्तम्। इतः परम् अग्रिमानुपपत्तिः ब्रह्मपुच्छं प्रतिष्ठा इत्यपि च अनुपपन्नम्। यदि आनन्दमय एव ब्रह्म स्यात् तदानीं ब्रह्मपुच्छं प्रतिष्ठा इति अग्रे श्रूयते। तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा इति श्रूयते। पुच्छत्वेन ब्रह्मणः निर्देशः कृतः। तदानीं यदि आनन्दमय एव ब्रह्म स्यात् तर्हि अत्र श्रूयमाण ब्रह्मशब्दस्य कोऽर्थः स्यात्? ब्रह्मपुच्छं प्रतिष्ठा इत्यत्र साक्षात् ब्रह्म स्वशब्देनैव गृहीतं वर्तते। तर्हि अत्र श्रूयमाणब्रह्मपदस्य अन्यैव अर्थः स्यात्। यदि आनन्दमय एव ब्रह्म तर्हि पुच्छशब्देन निर्दिष्टमानमपि ब्रह्म कथं भवति? ब्रह्मपुच्छं प्रतिष्ठा इत्यपि च अनुपपन्नं पृथक् ब्रह्मणः प्रतिष्ठात्वेन ग्रहणम्। अत्र पुच्छशब्देन निर्दिष्टं यद् ब्रह्म अथवा ब्रह्म इति स्वशब्देनैव निर्दिष्टमस्ति तस्य ब्रह्मणः आधारत्वं प्रतिपाद्यते, प्रतिष्ठात्वं प्रतिपाद्यते। तर्हि पृथक्तया तस्य प्रतिष्ठात्वं कथम् उपपद्यते? यदि आनन्दमय एव ब्रह्म स्यात् इत्यर्थः। यदि आनन्दमयस्य ब्रह्मत्वे स्वीकृते सति ब्रह्मणः अवयवित्वेन, नाम इत्युक्ते आनन्दमयः इदानीम् अवयवी जातः, तादृश अवयविनः पुनः पुच्छशब्देन अवयवत्वं कथम् उच्यते? अवयवी खलु इदानीम् आनन्दमयः ब्रह्म इति पक्षे अवयवी जातः। अवयविनः अवयवत्वं पुनः कथम् उच्यते इत्यर्थः। अतः पुच्छत्वेन प्रतिष्ठात्वेनापि तस्य ग्रहणं पृथक्तया न कृतं स्यात् इत्यर्थः। अतः एकत्रैव अवयवी भाव विरोधात् अत्र पुच्छशब्देन निर्दिष्टं यद् ब्रह्म तदेव ब्रह्म इति स्वीकर्तव्यं, न तु आनन्दमयस्य ब्रह्मत्वं। तथा स्वीकारे एकस्यैव अवयवित्वकल्पनम् उभयमपि विरुद्धमिति कृत्वा तत्याज्ञेयं स्यात्। ब्रह्मपुच्छं प्रतिष्ठा इत्यपि च अनुपपन्नं पृथक् ब्रह्मणः प्रतिष्ठात्वेन ग्रहणम्। तस्मात् कार्यपतितः एव आनन्दमयः न पर एव आत्मा। एतेन किं सिद्ध्यति? नाम एवं रूपेण बहुविध अनुपपत्तयः आनन्दमयः आत्मा इति पक्षे वर्तन्ते। अतः कार्यपतितः एव आनन्दमयः इति स्वीकर्तव्यम्। अर्थात् अत्र श्रूयमाणः यः आनन्दमयः सः विकारः एव। मयट् प्रत्ययस्य अत्र विकार इत्येव अर्थं स्वीकृत्य यथा पूर्वतनपर्यायेषु अन्नमयादीनां कार्यत्वं स्वीकृत्य तेषां वस्तुतः आत्मत्वं नास्ति, केवलम् उपासनार्थम् आत्मत्वं प्रतिपाद्य एकाग्रता सिद्ध्यर्थम् आत्मत्वं प्रतिपाद्य तत्सिद्धे सति पुनः अग्रिमस्य आन्तरस्य आत्मत्वम् उपदिष्टम्। तद्वदत्रापि हेयत्वेनैव आत्मा उपदिश्यते। नाम हेयत्वेन नाम कोऽर्थः? अग्रे विद्यमान स्वशब्देनैव यत्र ब्रह्म पुच्छत्वेन तस्य ब्रह्मणः ग्रहणाय एते सर्वेपि अत्र
प्रतिपादिताः इत्येव स्वीकर्तव्यं तदेव न्याय्यम् इति ज्ञायते। तस्मात् कार्यपतितः एव आनन्दमयः न पर एव आत्मा। अतः आनन्दमयः विकार एव न तु शुद्धः न परः आत्मा। निरतिशय आत्मा यः वर्तते, निरतिशय आनन्दरूपः आत्मा यः वर्तते, सः न अयम् आनन्दमयः। तर्हि कः आनन्द इति विद्याकर्मणो फलम्। तत्र आनन्दमयः इत्यस्ति। तर्हि आनन्दमय इत्यस्य कोऽर्थः? आनन्दः प्रकृत्यर्थः, मयट् इति प्रत्ययः। प्रकृत्यर्थः प्रत्यार्थः इति भवति खलु। तथा च यथा जिज्ञासा इत्यत्र ज्ञाधातुः सन्प्रत्ययः, ज्ञाधातोः प्रकृत्यर्थः कः भवति? ज्ञानमिति। सन्प्रत्ययस्य इच्छा इत्यर्थः। तद्वदत्र आनन्दमयः इत्यस्ति। आनन्दमयः इत्यत्र प्रकृत्यर्थः यः वर्तते सः आनन्दः। स च आनन्दः आनन्द इति प्रकृत्यंशेन तत्र उपासना कर्म फलभूतं प्रियमोदादिलक्षणं सुखम् अत्र प्रतिपाद्यते आनन्द इति। तदेव उक्तम् आनन्द इति विद्याकर्मणोः फलम्। उपासनायाः विद्याकर्मणोः नाम उपासनारूपकर्म यद्वर्तते तस्य फलभूतं सुखं यद्वर्तते तदेव अत्र आनन्दशब्देन प्रतिपादितमस्ति। अनन्तरम् आनन्द इति विद्याकर्मणोः फलं तद्विकारः आनन्दमयः। तद्विकारः इत्युक्ते अग्रे प्रत्ययः अस्ति मयट् प्रत्ययः। मयट् प्रत्ययस्य विकारार्थकत्वम् उक्तं। तथा च तादृश उपासना कर्मफलभूत सुखस्य विकारः अयम् इति अनेन ज्ञायते। अतः तद्विकारः तादृश उपासना फलरूप सुखस्य विकारः अयम् आनन्दमयः कार्यभूतः इत्यर्थः। स च विज्ञानमयाद् आन्तरः। तथा च अत्र तस्य आनन्दमयस्य सुखविकारस्य उपासनारूपसुखं यद्वर्तते तस्य विकारस्य तत्र आन्तरत्वम् उच्यते। विज्ञानमयापेक्षया आन्तरत्वम्। यथा इदानीम् अन्येषु सर्वेषु अपि चतुर्षु पर्यायेषु एकैकस्यापि अभ्यन्तरः कश्चन आत्मा वर्तते इत्युक्तं तद्वत् विज्ञानमयस्य आभ्यन्तरः अयम् आनन्दमयः यश्च फलरूपः अर्थात् फलरूपसुखस्य विकारभूतः इत्यर्थः। स च विज्ञानमयाद् आन्तरः। यज्ञादिहेतोः विज्ञानमयस्य आन्तरत्वश्रुतेः। विज्ञानमयो नाम कः? यज्ञादिहेतुत्वं तत्र उक्तम्। कुतः? निश्चयविज्ञाने सत्येव कश्चन नाम निश्चयविज्ञानं नाम कोऽर्थः? कर्म कथं कर्तव्यं, कर्मणः स्वरूपं किं, फलं किम् इत्यादि रूपेण यस्य ज्ञानं वर्तते स एव तत्र कर्मसु अधिक्रियते इति पूर्वं प्रतिपादितं। तथा च अर्थी समर्थो विद्वान् यजेते इत्यत्र विद्वान् शब्दस्य स एव अर्थः। तर्हि तादृशस्य ज्ञानपूर्वकस्यैव कर्मणि अधिकारः इत्यतः तत्र विज्ञानमयशब्देन निश्चयविज्ञानमेव उक्तम्। तत्र वेदार्थविषयकनिश्चयः इति प्रतिपादितम्। तदपेक्षयापि आनन्दमयस्य आन्तरत्वम् इत्यर्थः। कुतः? ज्ञानकर्मणोर्हि फलं भोक्तृत्वात् अन्तरतमं स्यात्। कुतः विज्ञानमयापेक्षया आनन्दमयः आन्तरः इति चेत् ज्ञानानन्तरं कर्म क्रियते तर्हि प्रथमं ज्ञानं ततः परं कर्म तस्य अनन्तरं फलम्। अतः जानाति इच्छति यतते क्रियायाः आनन्तर्यं, क्रियायाः अपि अपेक्षया आनन्तर्यं तस्य फलस्य। अत्र श्रूयमाणः आनन्दमयः किं रूपः? तत्र उपासनारूपकर्मफलस्य सुखस्य विकाररूपत्वं। तर्हि तादृश कर्मणाम् अनुष्ठानानन्तरं प्राप्यमाणं यत् सुखरूपं फलं तद्विकारत्वम् आनन्दमयस्य उच्यते इत्यतः प्रथमं विज्ञानं ततः परं कर्मानुष्ठानं ततः परं सुखम्। अतः आनन्दमयस्य ज्ञानकर्मणोर्हि फलं भोक्तृत्वात् अन्तरतमं स्यात्। अर्थात् भोक्तृत्वात् नाम अत्र भोक्तृशब्दः भोगमेव वदति। तथा च भोगार्थत्वात् अनुभवार्थत्वात् इत्युक्तम् इत्यर्थः। अतः अनुभवः कदा भवति इति चेत्
फलोदये सति अनुभवः भवति फलस्य। तर्हि फलोदयः केन भवति? कर्मणा भवति। कर्म कदा भवति? ज्ञाने सति भवति। अतः विज्ञानमयस्य पूर्वत्वं वक्तव्यं, नियतपूर्वत्वं वक्तव्यं। तथा च विज्ञानमयस्य पूर्वत्वं, ततः परं अनन्तरत्वं कस्य भवति? आनन्तर्यं कस्य भवति? आनन्दमयस्य भवति इति कृत्वा आनन्दमयस्य आन्तरत्वं वक्तव्यं। ज्ञानकर्मणोर्हि फलं भोक्तृत्वात् अन्तरत्वं स्यात्। अत्र भोक्तृत्वात् नाम भोगार्थत्वात् इत्यर्थः। अनन्तरं अन्तरतमश्च आनन्दमयः आत्मा पूर्वेभ्यः। अन्तरतमः तर्हि यदि आनन्दमयस्य आन्तरत्वं यदि उच्यते तर्हि किम् आयातं तत्र उच्यते? अन्तरतमश्च आनन्दमयः आत्मा पूर्वेभ्यः। पूर्वेषां सर्वेषामपि अपेक्षया अन्तरतमः नाम अत्यन्तम् अन्ते विद्यमानः, अन्ते विद्यमानः अन्तरतमः। इतोपि अन्ते कोऽपि कोशः नास्ति इत्यर्थः, अन्तिमः। अनन्तरं विद्याकर्मणोः प्रियाद्यर्थत्वाच्च, तत्र अन्तरतमफलविशिष्टः सन् आनन्दमयः आत्मा पूर्वेभ्यो विज्ञानमयान्तेभ्यः कोशेभ्यः अन्तरतमः भवति इत्यर्थः इति प्रतिपादितम्। अनन्तरं ननु आनन्दमयः न विद्याकर्मफलविशिष्टः किन्तु प्रियादिविशिष्टः, तस्य प्रियमेव शिरः इत्यादि श्रवणात् इति शङ्का क्रियते। अर्थात् अत्र आनन्दमयः यः श्रुतः सः विद्याकर्मफलविशिष्टः इति कथम्? कुतः? अत्र प्रियादिविशिष्टत्वं तस्य श्रूयते, तस्य प्रियमेव शिरः इति। तर्हि कर्मफलविशिष्टत्वं तस्य कथम् उच्यते इति चेत् तदानीम् उच्यते विद्याकर्मणोः प्रियाद्यर्थत्वाच्च। तर्हि विद्याकर्मणोः किं फलमभीष्टम् इति चेत् प्रियादिकमेव यदिष्यते, यदिच्छाविषयो भवति तादृशमेव अत्र इष्टम् इति कृत्वा तस्यैव फलरूपत्वम्। अतः तदुभयं समानमित्यर्थः। विद्याकर्मणोः प्रियाद्यर्थत्वाच्च। प्रियादीनां तत्र सुखरूपत्वात् विद्याकर्म तत्र फलात् प्रियादेः भेदः। वस्तुतः तत्र भेदो नास्ति इत्यर्थः, समानत्वमेव अत्र प्रतिपादितं भवति। तथा च प्रियादिप्रयुक्तेः विद्याकर्मणि तदेव समर्थ्यते भाष्यकारैः। प्रियादिप्रयुक्तेः विद्याकर्मणि, विद्याकर्मणोः प्रयोजकं किम् इति चेत् प्रियादिकमेव, प्रियमोद प्रमोदादयः एव, तत्प्राप्त्यर्थमेव विद्याकर्मणि अनुष्ठीयेते। तस्मात् प्रियादीनां फलस्वरूपाणाम् आत्मसन्निकर्षात् विज्ञानमयस्य आभ्यन्तरत्वम् उपपद्यते। तस्मात् प्रियादीनां फलरूपाणाम्, इदानीं प्रियादयः फलरूपाः सञ्जाताः, विद्याकर्मणोः फलस्वरूपाः। अतः फलस्वरूपाणाम् आत्मसन्निकर्षात्, आत्मसन्निकर्षान् नाम आत्मविशेषणत्वात् इत्यर्थः, विज्ञानमयस्य आभ्यन्तरत्वम् उपपद्यते। विज्ञानमयस्य अत्यन्तम् अन्तरतमत्वं सम्भवति, आभ्यन्तरत्वम् उपपद्यते। प्रियादिवासना निवृत्तो हि आनन्दमयः विज्ञानमयाश्रितः स्वप्ने उपलभ्यते। तर्हि तत्र आनन्दमयः कुत्र उपलभ्यते इति चेत् तत्र उच्यते प्रियादिवासना निवृत्तो हि आनन्दमयः। अर्थात् जागृतावस्थायां वैषयिकसुखानि वयं प्राप्नुमः। वैषयिकसुखानि नाम कोऽर्थः? यथा भोजनसुखं, निद्रासुखं, यत्किञ्चित् दर्शनसुखं, श्रवणसुखं, एतत् सर्वमपि तदुपाधिभिः जायमानः, विषयरूप उपाधिभिर्जायमानः सुखविशेषः। तदेव प्रियमोदादिकम् उच्यते, लौकिकं प्रियमोदादिकं तत्। तत्र प्रियादि वासना निवृत्ता, तेन काचिद् वासना उत्पद्यते, जागृतावस्थायाम् अनुभूयमान अनुभवैः काचिद् वासना उत्पद्यते। तथा च प्रियादिवासना निवृत्तः हि आनन्दमयः विज्ञानमयाश्रितः। विज्ञानमयमाश्रित्य एते अनुभवाः जायन्ते। तर्हि स्वप्नावस्था इति काचिदवस्था अस्ति, तत्र केवलं मनः भवति अथवा बुद्धिर्भवति, तदाश्रितः भवति। अर्थात् बाह्यपदार्थाः न भवन्ति। जागृतावस्था नाम का भवति? इन्द्रियादिभिः अर्थोपलब्धिर्जागरणम् इति जागृतावस्थायाः स्वरूपम् उक्तम्। इन्द्रियादिभिः तत्र उपलब्धिर्भवति, शब्दस्पर्शरूपरसगन्धाः। तथा च तत्र तादृशशब्दस्पर्शरूपरसगन्धवतां पदार्थानामपि उपलब्धिरस्ति।
स्वप्नावस्थायां तावत् वस्तूनि न सन् नाम वस्तूनि न सन्ति तथापि शब्दस्पर्शरूपरसगन्धाः एवमेव वस्तूनाम् आभासः सर्वस्यापि अनुभवस्तु भवति तर्हि कुत्र किमाश्रिताः ते इति चेत् बुद्ध्याश्रिताः वर्तन्ते तथा च समग्रस्वप्नावस्था विज्ञानमयमाश्रित्य प्रवर्तते अत एव अत्र उक्तं विज्ञानमयाश्रितः आनन्दमयः इत्युक्तम् अर्थात् आनन्दमयः तत्र विज्ञानमयमाश्रित्य आश्रितः स्वप्ने उपलभ्यते तथा च तत्रापि स्वप्नावस्थायामपि आनन्दः अनुभूयते तथा च तत्र आनन्दमयस्य विज्ञानमयस्य च भेदः ज्ञायते इत्यर्थः अन्यत्र तु भेदः न ज्ञायते यथा इदानीं जागृतावस्थायां सर्वमपि अत्यन्तं मिश्रितमस्ति इति कृत्वा विवेक्तुं न शक्नुमः वयम् अत एव श्रुतिरपि अत्रायं पुरुषः स्वयं ज्योतिः इति एकं वाक्यमस्ति अत्रायं पुरुषः स्वयं ज्योतिः इत्युक्ते आत्मनः स्वयं ज्योतिष्वं स्वप्रकाशरूपत्वं प्रतिपादयितुम् इष्टं श्रुतेः किन्तु कस्यामवस्थायाम् आत्मनः स्वप्रकाशस्वरूपत्वं प्रदर्शनीयम् इति चेत् जागृतावस्थायां प्रदर्शयितुं न शक्यते कुतः यतः जागृतादि अवस्थासु तत्सजातीय तत्र प्रकाशाः नैके उपलभ्यन्ते तर्हि आत्मनः प्रकाशः कः इति विवेक्तुं नैव शक्यते अपि च सोपाधिकः एव प्रकाशः यद्यपि सर्वोऽपि प्रकाशः आत्मनैव प्रकाशः तथापि तन्न ज्ञायते तत्र विविक्ततया इति कृत्वा स्वप्नावस्थां दृष्टान्ती कुर्वती श्रुतिः तत्र आत्मनः स्वयं ज्योतिष्कं प्रतिपादयति तद्वत् स्वप्नावस्थायां तावत् आनन्दमयस्य विज्ञानमयस्य च भेदः सुस्पष्टः कुतः वस्तुतः स्वप्न एव विज्ञानमयाश्रितः भवति आनन्दमयोऽपि तदाश्रितः भवति तदानीं तथा च विज्ञानमयस्यैव विकारः स्वप्नः विज्ञानमये विद्यमानये संस्कार विज्ञानमय नाम अत्र इदानीं बुद्धिरित्यर्थः तत्र बुद्धौ वासनाः भवन्ति तथा च अन्तःकरणे विद्यमानाः वासनाः एव तत्र वस्तुरूपेण परिणमन्ते तेषां वस्तूनां भोगः केन क्रियते इति चेत् आनन्दमयेनैव आनन्दमयकोश उपैतचैतन्येनैव अतः आनन्दमयकोशः तत्र इदानीं कर्ता जातः कर्म तु विज्ञानमयः इति कृत्वा कर्तृकर्मणोः भेदः सर्वदा वर्तते एव इति कृत्वा स्वप्नावस्थायाम् अयं विवेकः ज्ञायते अतः आनन्दमयः विज्ञानमयाश्रितः स्वप्नः उपलभ्यते तथा च आनन्दमयस्य आन्तरत्वम् एतेन ज्ञायते इति महता विस्तरेण विज्ञानमयापेक्षया आनन्दमयस्य आन्तरतमत्वं नाम सर्वेषाम् अपेक्षया आन्तरतमत्वम् आनन्दमयकोशस्य इति प्रतिपादितम् अग्रे तस्य आनन्दमयस्य आत्मनः इष्टपुत्रादिदर्शनजं प्रियं शिर इव शिरः प्राधान्यात् इदानीं शिरादि अवयवानां निरूपणम् तस्य आनन्दमयस्य आत्मनः एतादृशस्य आनन्दमयस्य आत्मनः इत्युक्ते अत्रापि इदानीम् आत्मनः उपासना कर्तव्या तथा च इदानीम् आनन्दमय एव आत्मा अस्मिन् पर्याये तादृश उपासनायाम् इष्टपुत्रादिदर्शनजं प्रियं शिर इव शिरः प्राधान्यात् अस्य आनन्दमयस्य शिरः इति दृष्टिः कुत्र कर्तव्या इति चेत् प्रिये तत्र तस्य प्रियमेव शिरः इत्युक्तम् प्रियस्य शिरस्त्वम् इत्यर्थः तस्य आनन्दमयस्य आत्मनः इष्टपुत्रादिदर्शनजं प्रियं शिरः प्रियं नाम किम् इष्टदर्शनेन या वृत्तिरुत्पद्यते इष्टदर्शनं नाम यत्किञ्चित् अस्माकम् यः कश्चन इच्छाविषयो वर्तते तस्य दर्शनमात्रेण अस्माकं काचित् सुखवृत्तिः उत्पद्यते तत् इष्टपुत्रादिदर्शनजम् इत्युक्तम् तथा च दर्शनेनैव अथवा दर्शनमात्रेण या सुखवृत्तिरुत्पद्यते सा सुखवृत्तिरेव प्रियम् इत्युच्यते तदेव शिरः मुख्यमस्ति अस्य आनन्दमयस्य प्राधान्यात् इत्युक्तम् अनन्तरं मोद इति प्रियलाभनिमित्तः हर्षः तत्र सुखस्यैव कश्चन वृत्तिविशेषः भवति अर्थात् भेदः भवति प्रियमिति एकं जातं दर्शनेन जायमाना वृत्तिः द्वितीयं किं मोदः इति प्रियलाभादिनिमित्तः हर्षः प्रियस्य दर्शनं
नाम इष्टस्य दर्शनं प्रियं भवति, इष्टस्य लाभः अथवा प्रियस्य लाभः लाभः नाम प्राप्त्या कश्चन हर्षः उत्पद्यते, हर्षविशेषः उत्पद्यते, तदेव अत्र मोदशब्देन उच्यते। तर्हि इष्टं प्राप्यते चेत् या सुखवृत्तिः सा सुखवृत्तिरेव मोदः इत्युच्यते। स एव प्रकृष्टः हर्षः प्रमोदः। तथा च इदानीं मोदः इष्टप्राप्त्या जायमानः अथवा इष्टलाभेन जायमानः हर्षविशेषः मोदः, स च दक्षिणः पक्षः। अनन्तरं प्रमोदः उत्तरः पक्षः। प्रमोदो नाम स एव प्रकृष्टः हर्षः प्रमोदः इत्युक्तम्। तदेव यदा अनुभूयते तदानीं कश्चन इदानीं इष्टं दृश्यते तदानीं काचित् सुखवृत्तिः, इष्टं लभ्यते तदानीं काचित् सुखवृत्तिः, तदिष्टं भुज्यते अनुभूयते तदानीम् इतोपि हर्षप्रकर्षः अनुभूयते। तथा च भोजनं दृष्टं सुखवृत्ति सामान्या सुखवृत्तिरुत्पद्यते, भोजनं प्राप्तं तेन इतोपि सुखं लभ्यते। यदा भोजनम् अनुभूयते तदानीं हर्षप्रकर्षः अनुभूयते। तादृशः प्रकृष्टः हर्षः प्रमोदः, प्रकृष्टः मोदः प्रमोदः। सः प्रमोदशब्देन अत्र उच्यते, स एव उत्तरः पक्षः। आत्मा कः इति चेत् आनन्द आत्मा इत्युक्तम्। आनन्दः एव आत्मा। आनन्दः इति पदेन अत्र सुखसामान्यम् उच्यते। तदेव अग्रे उक्तं सुखसामान्यम् आत्मा। सुखसामान्यम् इत्यस्य अर्थः सामान्यम् इत्युक्ते सुखत्वजातिरिति नार्थः। यथा आकाशत्वं न जाति तथा सुखत्वमपि न जाति। तर्हि अत्र किम् उच्यते? आकाशत्वमिति व्यवहारः वेदान्तिभिः न क्रियते वा तर्हि इति चेत् व्यवहारस्तु क्रियते। तर्हि तत्र सर्वैः क्रियते। आकाशत्वमिति नैयायिकैरपि क्रियते, किन्तु कैरपि तत् जाति इति न स्वीक्रियते। कुतः? तत्र नैयायिकमते तु तत्र जातिबाधकं वर्तते एकत्वमिति, व्यक्तेरभेदः इति। अस्माकं तावत् जातिरित्येव न स्वीक्रियते, अतः जातिर्नास्ति। किन्तु किं तर्हि तत् इति चेत् अनेकेषु वस्तुषु विद्यमानः समानो धर्मः। तर्हि समानः धर्मः अयं कश्चन। तर्हि आनन्दसामान्यम् इति यद्वर्तते एतत्तु प्रमोदादिष्वपि प्रवहति, सर्वत्र प्रवहति आनन्दविशेषः, आनन्दसामान्यं तत्। तदेव अत्र ब्रह्मरूपं वर्तते इति कृत्वा आनन्द इति पदेन सुखसामान्यम् उक्तं। तच्च शिर आदि अवयवरूपेण कल्पितानां प्रियादीनाम् आत्मा मध्यकायः इत्युक्तम्। आनन्द आत्मा इत्यत्र सुखसामान्यम् आत्मा, प्रियादीनां सुखावयवानां तेषु अनुस्यूतत्वात्। आनन्दस्य अनुस्यूतत्वं वर्तते। तस्यैव हर्षप्रकर्षे सति नानाविध नाम प्राप्नोति, संज्ञां प्राप्नोति। यदा सामान्यमन्दप्रकर्षः तदानीं प्रिय इति, अनन्तरं किञ्चित् मध्यमप्रकर्षः तदानीं मोदः इति, प्रकृष्टत्वं यदा प्राप्नोति तदानीं प्रमोदः इति। सर्वत्रापि किं सामान्यं कः नाम सामान्यधर्मः कः इति चेत् तत्र परब्रह्म नाम तद् आनन्द एव सर्वत्र अनुस्यूततया प्रभवति इत्यर्थः। इति आनन्दः इति परं ब्रह्म। तद्धि शुभकर्मणा प्रत्युपस्थाप्यमाने पुत्रमित्रादिविषयविशेष उपधावन्तःकरणवृत्तिविशेषे तमसा अप्रच्छाद्यमाने प्रसन्ने अभिव्यज्यते। तद्धि शुभकर्मणा प्रत्युपस्थाप्यमाने पुत्रमित्रादि विषयविशेष उपधावन्तःकरणवृत्तिविशेषे तमसा अप्रच्छाद्यमाने प्रसन्ने अभिव्यज्यते। इदानीं सुखवृत्तिविशेषः यः वर्तते नाम अथवा सुखसामान्यम् इति वा यद्वर्तते तत् शुभकर्मणा प्रत्युपस्थाप्यमाने इत्युक्ते वस्तुतः आत्मा एव आनन्दरूपः, स एव सर्वत्रापि अनुस्यूततया वर्तते इति वक्तव्यम्। तर्हि कथं हर्षप्रकर्षादिकम् अनुभूयते, तस्य तरतमभावः कथम् अनुभूयते इति वक्तव्यम्। उपक्रमे तावत् आनन्द एव नाम ब्रह्मैव सुखरूपम् इत्युक्तम्। सत्यं ज्ञानमनन्तं ब्रह्म इत्यादिना आनन्दरूपत्वमपि तस्य प्रतिपादितम्। यदि ब्रह्मैव आनन्दरूपं तर्हि समानतया तस्य अनुभवः स्यात् सर्वेषां। यतः ब्रह्म तु समं वर्तते, सर्वत्र समानतया अस्ति। तर्हि किमर्थं हर्षप्रकर्षादिकम् अनुभूयते अथवा तारतम्यं सुखतारतम्यं कुतः अनुभूयते? सुखतारतम्यं च श्रुतावपि प्रतिपाद्यते।
तर्हि इदं सर्वं कथम् उपपद्यते इति शङ्का भवति। तदानीम् उच्यते वस्तुतः परब्रह्मरूप आनन्द एव सर्वत्र अनुभूयते। तर्हि सर्वत्र अनुभूयमानस्य आनन्दस्य ब्रह्मरूपत्वमेव, किन्तु तद् ब्रह्म इदानीम् उपाधिना आवृतमित्यतः तत्तदुपाधि द्वारा यदा आत्मनः आनन्द एव प्रकाशते तदानीम् उपाधिजन्यः इव सः भवति। उपाधि प्रकर्षेण तस्यापि आनन्दस्य प्रकर्षः, उपाधेः दोषेण आनन्दस्यापि मन्दत्वम् इत्येवं रूपेण तरतमभावः उपाधिजन्यः अस्ति। तत्र कारणान्तराण्यपि वर्तते। तादृश आनन्दस्य तु तत्र तरतमभावो वर्तते। तत् कथम् इति प्रतिपाद्यते। तद्धि शुभकर्मणा प्रत्युपस्थाप्यमाने एकनिमिषः तद्धि शुभकर्मणा प्रत्युपस्थाप्यमाने पुत्रमित्रादि विषयविशेष उपधावन्तःकरणवृत्तिविशेषे तमसा अप्रच्छाद्यमाने प्रसन्ने अभिव्यज्यते। आनन्दः शुभकर्मण इदानीं लौकिकानन्दः यः वर्तते अथवा विषयजन्य आनन्दः इति यदस्माभिः तत्र उच्यते तत् सर्वमपि शुभकर्मणा प्रत्युपस्थाप्यमाने तत्र निमित्तं किञ्चित् भवति। अस्माकं प्रारब्धमिति इति अस्त्येव। प्रारब्धं तावत् पुण्यं पापमिति तत्र तद्द्वाभ्यां विशिष्टमस्ति। तथा च पुण्येन कर्मणा सुखं जायते, पापेन कर्मणा दुःखं जायते। अत एव अत्र इदानीं पुण्यकर्मणः फलं यद्वर्तते सुखमिति तद्विषये चर्चा जायमाना अस्ति इति कृत्वा तस्य निमित्तं भाष्यकाराः वदन्ति शुभकर्मणा इति। तथा च पुण्यकर्मणा एव सुखं जायते। तादृश शुभकर्म निमित्तं यत् फलं तस्य यत् फलं तदेव सुखं। तथा च शुभकर्मणा प्रत्युपस्थाप्यमाने, प्रत्युपस्थाप्यमाने इति पदं वृत्तिविशेषः इत्यस्य विशेषणम्। अर्थात् अग्रे वृत्तिविशेषे इति अग्रे अस्ति। प्रत्युपस्थाप्यमाने पुत्रमित्रादि विषयविशेषोपधावन्तःकरणवृत्तिविशेषे, अन्तःकरणवृत्तिविशेषे इत्यस्य विशेषणम्। प्रत्युपस्थाप्यमाने वृत्तिविशेषे, कीदृशवृत्तिविशेषे? पुत्रमित्रादि विषयविशेष उपधावन्तःकरणवृत्तिविशेषे। उपाधि उपाधयः अन्तःकरणवृत्तयः। कीदृश उपाधयस्ते इति चेत् पुत्रमित्रादि, एवं खलु। नाम विषयाः, नाना विषयाः, येन विषयेन अस्माकं सुखं जायते ते सर्वेपि विषयाः अत्र उपाधिशब्देन स्वीकर्तव्याः। अत एव पुत्रमित्रादि विषयाः इत्युक्तं। पुत्रमित्रादि विषयविशेष उपधावन्तःकरणम्, अर्थात् पुत्रमित्रादयः एव उपाधयः। तादृश उपाधिविशिष्ट अन्तःकरणवृत्तिविशेषे प्रत्युपस्थाप्यमाने इत्यर्थः। शुभकर्मणा एतादृश एतादृश उपाधिविशिष्ट वृत्तिः तत्र उपस्थापिता भवति। तथा च तमसा अप्रच्छाद्यमाने किं भवति? अन्तःकरणवृत्त्या तादृश अज्ञानस्य, तद्विषयक अज्ञानस्य निवृत्तिर्भवति। अत्र किम् उच्यमानमस्ति? वैषयिकः आनन्दः कथम् अनुभूयते अस्माभिः इति विव्रियमाणमस्ति। वैषयिकानन्दस्यापि सुख नाम ब्रह्मरूपत्वमेव अस्माभिः स्वीक्रियते चेदपि तरतमभावः तत्र कथम्, उत्कर्षापकर्षभावः कथम् इति चिन्त्यमानमस्ति। उत्कर्षापकर्षभावः वैषयिकानन्दस्य उपाधिजन्यः इत्युक्तम्, उपाधिकल्पितत्वम् उक्तम्। तथा च उपाधौ विद्यमान उत्कर्ष अपकर्षः तदुपहिते आनन्दे आरोप्यते। तर्हि उपाधयः के इति चेत् सुख नाम सुखम् अथवा अनुकूलतया यद् वेदयति तत्सर्वम् उपाधिरेव अस्माकं कृते। तर्हि पुत्रमित्रादयः सर्वेपि उपाधयः। तादृश उपाधि नाम तादृश उपाधिविशिष्ट अन्तःकरणवृत्ति, अन्तःकरणवृत्तिः काचित् उत्पद्यते खलु, तद्विषयक अन्तःकरणवृत्तिः इत्यर्थः। तेन किं भवति? तत्तद्विषये विद्यमान अज्ञानावरणं नश्यति। इदं तु अस्माभिः प्रत्यक्षप्रक्रियायां दृष्टं। प्रत्यक्षज्ञाने उत्पद्यमानेऽपि तत् अन्तःकरणं तद्देशं गत्वा तदाकारेण परिणमते यदा, तदानीं तद्देशस्थ अज्ञानावरणं नश्यति। तर्हि अज्ञानावरणस्य नाशार्थमेव वृत्तिः स्वीक्रियते। तथा च आवरणाभिभवार्था वृत्तिः इति पक्षः। तथा च आवरणस्य अभिभवः स्यात् यावत्पर्यन्तं विषयावच्छिन्न चैतन्यस्य आवरणं न अभिभूयते
तावत्पर्यन्तं तादृशविषयावच्छिन्नचैतन्यस्य यत् सद्रूपत्वम् आनन्दरूपत्वं वा इदं न भासते, न भासते इत्यतः भासनार्थं तस्य प्रकाशार्थं तस्य ज्ञानार्थं तावत् प्रथमं विषयावच्छिन्नचैतन्यस्य आवरणं तत्र नष्टं स्यात्। तदर्थमुच्यते पुत्रमित्रादिविषयविशेष उपधावन्तःकरणवृत्तिविशेषे तमसा अप्रच्छाद्यमाने। नाम यदा वृत्तिरुत्पद्यते तदानीं तदावृतं यत् तमः तस्य अभिभवः भवति। तदानीं प्रसन्ने, तदानीं प्रसन्नता उत्पद्यते। आवरणस्य अभिभवानन्तरं तत्र प्रसन्नता भवति। तदानीं प्रसन्ने सति अभिव्यज्यते। किम् अभिव्यज्यते इति चेत् सुखम् अभिव्यज्यते। कुतः? यथा इदानीम् अयं घटः इति ज्ञानप्रक्रिया यथा तथैव इदमपि स्वीकर्तव्यम्। अयं घटः इति ज्ञानं कथम् उत्पद्यते? घटम् आवृत्य तमः तिष्ठति। घटेन साकं यदा इन्द्रियसन्निकर्षः जातः तदानीम् इन्द्रियादिद्वारा अन्तःकरणं बहिर्गच्छति। बहिर्गत्वा विषयदेशं गत्वा विषयाकारेण परिणमते। तदानीं घटाकारेण इदानीम् अन्तःकरणं परिणतं। तदेव वृत्तिरित्युच्यते। तादृश अन्तःकरणवृत्त्या घटदेशस्थ अज्ञानावरणं नश्यति। यदा घटदेशस्थ अज्ञानावरणं नश्यति तदानीं घटावच्छिन्न चैतन्यस्य प्रकाशः अथवा प्रतिफलनम् अन्तःकरणवृत्तौ भवति। तादृश अन्तःकरणवृत्तौ प्रतिफलित विषयावच्छिन्न चैतन्यमेव घटज्ञानम् इत्युच्यते। तद्वदेव अत्रापि विषयावच्छिन्न चैतन्यस्य यदा भानं भवति तदानीं तस्य सुखरूपत्वात् सुखमपि अभिव्यज्यते इत्यर्थः। नाम तदुपाधि द्वारा इति तु अत्र ज्ञातव्यम्। किं जातम् इदानीं? शुभकर्मापि निमित्तं वर्तते। तस्य यावत् शुभकर्म वर्तते तावत् तत्सुखम् अभिव्यज्यते। तद्वत् शुभकर्मणा प्रत्युपस्थाप्यमाने पुत्रमित्रादि विषयविशेष उपधावन्तःकरणवृत्तिविशेषे तमसा अप्रच्छाद्यमाने प्रसन्ने अभिव्यज्यते। तद्विषयसुखमिति प्रसिद्धं लोके। यद्यपि आत्मनः एव सुखं तत्, विषयावच्छिन्न चैतन्यस्य सुखं तत् न तु विषयस्य। विषयस्य कथञ्चिदपि सुखरूपत्वं नास्ति, जडत्वादेव। तर्हि घटः न सुखरूपः, पटः न सुखरूपः। तथापि घटेनापि सुखं जायते, पटेनापि सुखं जायते, भोजनेनापि सुखं जायते। इदं कथमिति चेत् सर्वोऽपि विषयः चैतन्ये अध्यस्तः। तर्हि चैतन्यस्य अधिष्ठानत्वं, सर्वजगत्प्रति अधिष्ठानत्वं वर्तते। तादृश अधिष्ठानत्वम् अस्ति इति कृत्वा सर्वं तत्र आरोपितम्। अत एव अधिष्ठानस्य ब्रह्मणः यः आनन्दः, नाम आनन्दरूपत्वं, तत् तत्र आरोपित उपाधयः ये वर्तन्ते तद्वारा यदा प्रकाश्यते तदानीं तस्य आनन्दः, नाम उपाधेरानन्दः इति अस्माकं व्यवहारः। घटानन्दः, पटानन्दः इति यथा घटज्ञानं पटज्ञानम् इत्युच्यते, तथा च तद्वत् अत्र घटानन्दः पटानन्दः विषयानन्दः इत्येवं रूपेण वैषयिक आनन्दस्य संज्ञा भवति, व्यवहारः भवति। वस्तुतः वैषयिक आनन्दाः सर्वेपि ब्रह्मस्वरूप आनन्द एव इति तद्विषयसुखमिति प्रसिद्धं लोके। लोके एवं प्रसिद्धम्। तद्वृत्तिविशेषप्रत्युपस्थापकस्य कर्मणः अनवस्थितत्वात् सुखस्य क्षणिकत्वम्। तर्हि इदं सुखं यदि आत्मरूपम् उपाधिना अभिव्यज्यते तावदेव इति यदि स्वीक्रियते तर्हि कथं ब्रह्मणः आनन्दस्य अनित्यत्वं? कुतः? विषयसुखं सर्वमपि, वैषयिकं सुखं सर्वमपि अनित्यम्। अत एव तत्र संसारे मतिर्न कर्तव्या। कुतः? तत्र दुःखत्रयाभिघाता जिज्ञासा तदपघातके हेतौ दृष्टे सा पार्था च नैकान्तात्यन्ततो भावात् इत्यत्र सांख्यकारिकायामपि तदेव उक्तम्। एकान्ततः अत्यन्ततश्च दुःखस्य अभावः नास्ति इति। तद्वदत्रापि सुखस्यापि वैषयिकसुखस्यापि अत्यन्त नाम निरतिशयत्वं नानुभूयते। कुतः? उपाधीनाम् एव निरतिशयत्वं नास्ति। अतः उपाधिद्वारा प्रकाश्यमानस्य आनन्दस्य निरतिशयत्वं कथं स्यात्? अतः किं कर्तव्यं? ब्रह्मरूप आनन्दस्य प्राप्त्यर्थं प्रयत्नः कर्तव्यः। अतः आत्मावारे द्रष्टव्यः, श्रोतव्यः इति श्रुत्या प्रतिपाद्यते। इदानीं वैषयिकानन्दस्य ब्रह्मरूपत्वं भवद्भिरुच्यते, तस्य अनित्यत्वं कथम् इति चेत् तदानीमुच्यते तद्वृत्तिविशेषप्रत्युपस्थापकस्य कर्मणः, नाम वृत्तिविशेषप्रत्युपस्थापकस्य कर्मणः अनवस्थितत्वात्। नाम वृत्तिं प्रति यत् कारणं,
वृत्तौ जननीये किम् अपेक्षते तस्य अनित्यत्वमस्ति। नाम वृत्तिजनकसाधनस्य अनित्यत्वं नाम तदेव शुभकर्म इत्यादिकम् उक्तं। तर्हि कर्मनिमित्ततया वृत्तिरुत्पद्यते। वृत्त्युदये पुनः अन्याः सामग्र्यः अपि अपेक्षिताः स्युः। एतेषां सर्वेषामपि कारणीभूतानाम् अनित्यत्वादेव जनित नाम तद्द्वारा प्रकाश्यमानस्यापि आनन्दस्य क्षणिकत्वम्। तद् निमित्तं यावत्पर्यन्तं तिष्ठति तावत्पर्यन्तं नैमित्तिकमपि भवति इति न्यायः। अतः क्षणिकत्वं तद्यदा अन्तःकरणं तपसा तमोघ्नेन विद्यया ब्रह्मचर्येण श्रद्धया च निर्मलत्वम् आपद्यते यावद्यावत् तावत्तावत् विविक्ते प्रसन्ने अन्तःकरणे आनन्दविशेषः उत्कृष्यते विपुली भवति। तथा च तत्र यदा यदा सामग्र्याः वैपुल्यं प्राप्यते तथा तथा तेन जायमान आनन्दस्यापि प्रकर्षत्वं। तद्यदा अन्तःकरणं तपसा तमोघ्नेन इत्युक्ते दमादिभिः इत्यर्थः। तमोघ्नेन नाम अज्ञाननिवारकेन विद्यया नाम अत्र उपासनादिना ब्रह्मचर्येण उपासना ब्रह्मचर्यं श्रद्धा शमदमादिकं श्रद्धया च निर्मलत्वम् आपद्यते। चित्तं यदा निर्मलत्वं नैर्मल्यं प्राप्नोति तदा यावद्यावत् नैर्मल्यं प्राप्नोति तावत्तावत् विविक्ते प्रसन्ने अन्तःकरणे आनन्दविशेषः उत्कृष्यते। यथा यथा चित्तस्य शुद्धिः सम्पाद्यते अस्माभिः रागद्वेषादिकालुष्यं निवार्यते तथा तथा ततः प्रकाश्यमान आनन्दस्यापि तत्र प्रकर्षत्वम् अनुभूयते। अतः चित्तस्य कालुष्यं चित्तस्य नैर्मल्यम् एतदेव आनन्दस्य उत्कर्ष अपकर्षयोः प्रयोजकं भवति इति अस्य तत्र सारः। पुनः अस्य अग्रिमविवरणम् अग्रिमकक्षायां क्रियते, सोमवासरे क्रियते। शङ्काः सन्ति वा? नो चेत् समापयामः। ओम सहना भवतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।